तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारजानव्यो अस्मान् स्वस्ति भरति दुर्गानि विश्वा पूश्च पृथिवी बहुला न वृवी भवातोकाय तनयाज संयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावा दुरितादिबर्षि अग्ने त्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविदा तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमा सदस्तात् स नः परुषतति दुर्गानि विश्वाक्षामद्देवो अतिदुरितात्यग्निः पत्नोषिकमीड्यो अध्वरेषु थनाश्च होता नव्यसतस्ये स्वाञ्चाग्ने तनवं विप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभिद्युस्तमजिजो निषित्तं तवेन्द्रविष्णो रनुसञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवीं लोकह्यमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्।